श्रीनारायणस्तोत्रम्। नारायणाय नलिनायतलोचनाय नाथाय पत्ररथनायकवाहनाय नालीकसद्मरमणीयभुजान्तराय नव्याम्बुदाभरुचिराय नमः परस्मै। ॐ नमो वासुदेवाय लोकानुग्रहकारिणे धर्मस्य स्थापनार्थाय यथेच्छवपुषे नमः। सृष्टिस्थित्यनुसंहारान् मनसा कुर्वते नमः। संहृत्य सकलान् लोकान् शायिने वटपल्लवे सदानन्दाय शान्ताय चित्स्वरूपाय विष्णवे स्वेच्छाधीनचरित्राय निरीशायेश्वराय च मुक्तिप्रदायिने सद्यो मुमुक्षूणां महात्मनां वसते भक्तचित्तेषु हृदये योगिनामपि। चराचरमिदं कृत्स्नं तेजसा व्याप्य तिष्ठते विश्वाधिकाय महतो महतेडोरडीयसे तूयमानाय दान्ताय वाक्यैरुपनिषद्भवैः अपारघोरसंसार सागरोत्तारहेतवे नमस्ते लोकनाथाय लोकातीताय ते नमः। नमः परमकल्याण निधये परमात्मने अच्युताय प्रमेयाय निर्गुणाय नमो नमः। नमः सहस्रशिरसे नमः सततभास्वते नमः कमलनेत्राय नमोऽनन्ताय विष्णवे नमस्त्रिमूर्तये धात्रे नमस्त्रियुगशक्तये नमः समस्तसुहृदे नमः सततजिष्णवे शङ्खचक्रगदापद्म धारिणे लोकधारिणे स्फुरत्किरीटकेयूर मुकुटाङ्गदधारिणे निर्द्वन्द्वाय निरीहाय निर्विकाराय वै नमः। पाहि मां पुण्डरीकाक्ष शरण्यशरणागतं त्वमेव सर्वभूतानामाश्रयः परमागतिः। त्वयि स्थितं यथा चित्तं न मे चञ्चलतां व्रजेत् तथा प्रसीद देवेश शरण्यं त्वागतोऽस्म्यहम्। नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमो नमः। श्रीविष्णुशतनामस्तोत्रम्। वासुदेवं हृषीकेशं वामनं जलशायिनं जनार्दनं हरिं कृष्णं श्रीवक्षं गरुडध्वजं वाराहं पुण्डरीकाक्षं नृसिंहं नरकान्तकम् अव्यक्तं शाश्वतं विष्णुमनन्तमजमव्ययं नारायणं गदाध्यक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोद्धरं देवं भूधरं भुवनेश्वरं वेत्तारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्भं पीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दिकेश्वरं रामं रामं हयग्रीवं भीमं रौद्रं भवोद्भवं श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधं दामोदरं दयोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णु मानन्दं वसुदेवजं हिरण्यरेतसं दीप्तं
पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्यायुतसमप्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं ज्योतिरूपमरूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेशं सर्वतोमुखं ज्ञानं कूटस्थमचलं ज्ञानदं परमं प्रभुं योगीशं योगनिष्णान्तं योगिनं योगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नाम शतं दिव्यं वैष्णवं खलु पापहं व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय स भवेद्वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णुसायुज्यमाप्नुयात् चान्द्रायणसहस्राणि कन्यादानशतानि च गवां लक्षसहस्राणि मुक्तिभागी भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः। श्रीविष्णुपञ्जरस्तोत्रम् परं परस्मात् प्रकृतेरनादिमेकं निविष्टं बहुधा गुहायां सर्वालयं सर्वचराचरस्थं नमामि विष्णुं जगदेकनाथम्। ॐ विष्णुपञ्जरकं दिव्यं सर्वदुष्टनिवारणम् उग्रतेजो महावीर्यं सर्वशत्रुनिकृन्तनं त्रिपुरं दहमानस्य हरस्य ब्रह्मणो हितं तदहं सम्प्रवक्ष्यामि आत्मरक्षाकरं नृणां पादौ रक्षतु गोविन्दो जङ्घे चैव त्रिविक्रमः ऊरू मे केशवः पातु कटिं चैव जनार्दनः नाभिं चैवाच्युतः पातु गुह्यं चैव तु वामनः उदरं पद्मनाभश्च पृष्ठं चैव तु माधवः वामपार्श्वं तथा विष्णुर्दक्षिणं मधुसूदनः बाहू वै वासुदेवश्च हृदि दामोदरस्तथा कण्ठं रक्षतु वाराहः कृष्णश्च मुखमण्डलं माधवः कर्णमूले तु ऋषिकेशश्च नासिके नेत्रे नारायणो रक्षे ललाटं गरुडध्वजः कपोलौ केशवो रक्षेत् द्वैकुण्ठः सर्वतो दिशं श्रीवत्साङ्कश्च सर्वेषा मङ्गानां रक्षको भवेत् पूर्वस्यां पुण्डरीकाक्ष आग्नेयां श्रीधरस्तथा दक्षिणे नारसिंहश्च नैऋत्यां माधवोऽवतु पुरुषोत्तमो वारुण्यां वायव्यां च जनार्दनः गदाधरस्तु कौबेर्या मीशान्यां पातु केशवः आकाशे च गदा पातु पाताले च सुदर्शनं सन्नद्धः सर्वगात्रेषु प्रविष्टो विष्णुपञ्जरः विष्णुपञ्जरविष्टोऽहं विचरामि महीतले राजद्वारे पथे घोरे संग्रामे शत्रुसङ्कटे
नदीषु चरणे चैव चोरव्याघ्रभयेषु च डाकिनीप्रेतभूतेषु भयं तस्य न जायते। रक्ष रक्ष महादेव रक्ष रक्ष जनेश्वर रक्षन्तु देवताः सर्वा ब्रह्म विष्णु महेश्वराः। जले रक्षतु वाराहः स्थले रक्षतु वामनः अटव्यां नारसिंहश्च सर्वतः पातु केशवः। दिवा रक्षतु मां सूर्यो रात्रौ रक्षतु चन्द्रमाः। पन्थानं दुर्गमं रक्षेत् सर्वमेव जनार्दनः। रोगविघ्नहतश्चैव ब्रह्मः गुरुतल्पगः। स्त्रीहन्ता बालघाती च सुरापो वृषलीपतिः। मुच्यते सर्वपापेभ्यो यः पठेन्नात्र संशयः। अपुत्रो लभते पुत्रं धनार्थी लभते धनं। विद्यार्थी लभते विद्यां मोक्षार्थी लभते गतिम्। आपदो हरते नित्यं विष्णुस्तोत्रार्थसम्पदा। यस्त्विदं पठते स्तोत्रं विष्णुपञ्जरमुत्तमम्। मुच्यते सर्वपापेभ्यो विष्णुलोकं स गच्छति। गोसहस्रफलं तस्य वाजपेयशतस्य च अश्वमेधसहस्रस्य फलं प्राप्नोति मानवः। सर्वकामं लभेदस्य पठनान्नात्र संशयः। जले विष्णुः स्थले विष्णुर्विष्णुः पर्वतमस्तके। ज्वालामालाकुले विष्णुः सर्वं विष्णुमयं जगत्। नारायणाय नलिनायतलोचनाय नाथाय पत्ररथनायकवाहनाय नालीकसद्मरमणीयभुजान्तराय नव्याम्बुदाभरुचिराय नमः परस्मै। ॐ नमो वासुदेवाय लोकानुग्रहकारिणे धर्मस्य स्थापनार्थाय यथेच्छवपुषे नमः। सृष्टिस्थित्यनुसंहारान् मनसा कुर्वते नमः। संहृत्य सकलान् लोकान् शायिने वटपल्लवे। सदानन्दाय शान्ताय चित्स्वरूपाय विष्णवे। स्वेच्छाधीनचरित्राय निरीशायेश्वराय च मुक्तिप्रदायिने सद्यो मुमुक्षूणां महात्मनां। वसते भक्तचित्तेषु हृदये योगिनामपि। चराचरमिदं कृत्स्नं तेजसा व्याप्य तिष्ठते। विश्वाधिकाय महतो महतेडोरडीयसे। तूयमानाय दान्ताय वाक्यैरुपनिषद्भवैः। अपारघोरसंसार सागरोत्तारहेतवे। नमस्ते लोकनाथाय लोकातीताय ते नमः। नमः परमकल्याण निधये परमात्मने। अच्युताय प्रमेयाय निर्गुणाय नमो नमः। नमः सहस्रशिरसे नमः सततभास्वते। नमः कमलनेत्राय नमोऽनन्ताय विष्णवे। नमस्त्रिमूर्तये धात्रे नमस्त्रियुगशक्तये। नमः समस्तसुहृदे नमः सततजिष्णवे। शङ्खचक्रगदापद्म धारिणे लोकधारिणे। स्फुरत्किरीटकेयूर मुकुटाङ्गदधारिणे।
निर्द्वन्द्वाय निरीहाय निर्विकाराय वै नमः। पाहि मां पुण्डरीकाक्ष शरण्यशरणागतं। त्वमेव सर्वभूतानामाश्रयः परमागतिः। त्वयि स्थितं यथा चित्तं न मे चञ्चलतां व्रजेत्। तथा प्रसीद देवेश शरण्यं त्वागतोऽस्म्यहम्। नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमो नमः। वासुदेवं हृषीकेशं वामनं जलशायिनं जनार्दनं हरिं कृष्णं श्रीवक्षं गरुडध्वजं वाराहं पुण्डरीकाक्षं नृसिंहं नरकान्तकम् अव्यक्तं शाश्वतं विष्णुमनन्तमजमव्ययम् नारायणं गदाध्यक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोद्धरं देवं भूधरं भुवनेश्वरं वेत्तारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्भं पीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दिकेश्वरं रामं रामं हयग्रीवं भीमं रौद्रं भवोद्भवं श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधं दामोदरं दयोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णुमानन्दं वसुदेवजं हिरण्यरेतसं दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्यायुतसमप्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं ज्योतिरूपमरूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेशं सर्वतोमुखं ज्ञानं कूटस्थमचलं ज्ञानदं परमं प्रभुं योगीशं योगनिष्णान्तं योगिनं योगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नाम शतं दिव्यं वैष्णवं खलु पापहं व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय स भवेद्वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णुसायुज्यमाप्नुयात् चान्द्रायणसहस्राणि कन्यादानशतानि च गवां लक्षसहस्राणि मुक्तिभागी भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः परं परस्मात् प्रकृतेरनादिमेकं निविष्टं बहुधा गुहायां सर्वालयं सर्वचराचरस्थं नमामि विष्णुं जगदेकनाथम् ॐ विष्णुपञ्जरकं दिव्यं सर्वदुष्टनिवारणम् उग्रतेजो महावीर्यं सर्वशत्रुनिकृन्तनं त्रिपुरं दहमानस्य हरस्य ब्रह्मणो हितं तदहं सम्प्रवक्ष्यामि आत्मरक्षाकरं नृणां पादौ रक्षतु गोविन्दो
जङ्घे चैव त्रिविक्रमः ऊरू मे केशवः पातु कटिं चैव जनार्दनः नाभिं चैवाच्युतः पातु गुह्यं चैव तु वामनः उदरं पद्मनाभश्च पृष्ठं चैव तु माधवः वामपार्श्वं तथा विष्णुर्दक्षिणं मधुसूदनः बाहू वै वासुदेवश्च हृदि दामोदरस्तथा कण्ठं रक्षतु वाराहः कृष्णश्च मुखमण्डलम् माधवः कर्णमूले तु ऋषिकेशश्च नासिके नेत्रे नारायणो रक्षे ललाटं गरुडध्वजः कपोलौ केशवो रक्षेत् द्वैकुण्ठः सर्वतो दिशम् श्रीवत्साङ्कश्च सर्वेषा मङ्गानां रक्षको भवेत् पूर्वस्यां पुण्डरीकाक्ष आग्नेयां श्रीधरस्तथा दक्षिणे नारसिंहश्च नैऋत्यां माधवोऽवतु पुरुषोत्तमो वारुण्यां वायव्यां च जनार्दनः गदाधरस्तु कौबेर्या मीशान्यां पातु केशवः आकाशे च गदा पातु पाताले च सुदर्शनम् सन्नद्धः सर्वगात्रेषु प्रविष्टो विष्णुपञ्जरः विष्णुपञ्जरविष्टोऽहं विचरामि महीतले राजद्वारे पथे घोरे सङ्ग्रामे शत्रुसङ्कटे नदीषु चरणे चैव चोरव्याघ्रभयेषु च डाकिनी प्रेतभूतेषु भयं तस्य न जायते रक्ष रक्ष महादेव रक्ष रक्ष जनेश्वर रक्षन्तु देवताः सर्वा ब्रह्म विष्णु महेश्वराः जले रक्षतु वाराहः स्थले रक्षतु वामनः अटव्यां नारसिंहश्च सर्वतः पातु केशवः दिवा रक्षतु मां सूर्यो रात्रौ रक्षतु चन्द्रमाः पन्थानं दुर्गमं रक्षेत् सर्वमेव जनार्दनः रोगविघ्नहतश्चैव ब्रह्मः गुरुतल्पगः स्त्रीहन्ता बालघाती च सुरापो वृषलीपतिः मुच्यते सर्वपापेभ्यो यः पठेन्नात्र संशयः अपुत्रो लभते पुत्रं धनार्थी लभते धनं विद्यार्थी लभते विद्यां मोक्षार्थी लभते गतिम् आपदो हरते नित्यं विष्णुस्तोत्रार्थसम्पदा यस्त्विदं पठते स्तोत्रं विष्णुपञ्जरमुत्तमम् मुच्यते सर्वपापेभ्यो विष्णुलोकं स गच्छति गोसहस्रफलं तस्य वाजपेयशतस्य च अश्वमेधसहस्रस्य फलं प्राप्नोति मानवः सर्वकामं लभेदस्य पठनान्नात्र संशयः जले विष्णुः स्थले विष्णुर्विष्णुः पर्वतमस्तके ज्वालामालाकुले विष्णुः सर्वं विष्णुमयं जगत् नारायणाय नलिनाय तलोचनाय नाथाय पत्ररथनायक वाहनाय
नालीकसद्मरमणीयभुजान्तराय नव्याम्बुदाभरुचिराय नमः परस्मै। ॐ नमो वासुदेवाय लोकानुग्रहकारिणे धर्मस्य स्थापनार्थाय यथेच्छवपुषे नमः। सृष्टिस्थित्यनुसंहारान् मनसा कुर्वते नमः। संहृत्य सकलान् लोकान् शायिने वटपल्लवे सदानन्दाय शान्ताय चित्स्वरूपाय विष्णवे स्वेच्छाधीनचरित्राय निरीशायेश्वराय च मुक्तिप्रदायिने सद्यो मुमुक्षूणां महात्मनां वसते भक्तचित्तेषु हृदये योगिनामपि। चराचरमिदं कृत्स्नं तेजसा व्याप्य तिष्ठते विश्वाधिकाय महतो महतेडोरडीयसे तूयमानाय दान्ताय वाक्यैरुपनिषद्भवैः अपारघोरसंसार सागरोत्तारहेतवे नमस्ते लोकनाथाय लोकातीताय ते नमः। नमः परमकल्याण निधये परमात्मने अच्युताय प्रमेयाय निर्गुणाय नमो नमः। नमः सहस्रशिरसे नमः सततभास्वते नमः कमलनेत्राय नमोऽनन्ताय विष्णवे नमस्त्रिमूर्तये धात्रे नमस्त्रियुगशक्तये नमः समस्तसुहृदे नमः सततजिष्णवे शङ्खचक्रगदापद्म धारिणे लोकधारिणे स्फुरत्किरीटकेयूर मुकुटाङ्गदधारिणे निर्द्वन्द्वाय निरीहाय निर्विकाराय वै नमः। पाहि मां पुण्डरीकाक्ष शरण्यशरणागतं त्वमेव सर्वभूतानामाश्रयः परमागतिः। त्वयि स्थितं यथा चित्तं न मे चञ्चलतां व्रजेत् तथा प्रसीद देवेश शरण्यं त्वागतोऽस्म्यहम्। नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमो नमः। वासुदेवं हृषीकेशं वामनं जलशायिनं जनार्दनं हरिं कृष्णं श्रीवक्षं गरुडध्वजं वाराहं पुण्डरीकाक्षं नृसिंहं नरकान्तकम् अव्यक्तं शाश्वतं विष्णु मनन्तमजमव्ययं नारायणं गदाध्यक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोद्धरं देवं भूधरं भुवनेश्वरं वेत्तारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्भं पीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दिकेश्वरं रामं रामं हयग्रीवं भीमं रौद्रं भवोद्भवं श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधं दामोदरं दयोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णु मानन्दं वसुदेवजं हिरण्यरेतसं दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्यायुतसमप्रभं
मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं ज्योतिरूपमरूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेशं सर्वतोमुखं ज्ञानं कूटस्थमचलं ज्ञानदं परमं प्रभुं योगीशं योगनिष्णान्तं योगिनं योगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नाम शतं दिव्यं वैष्णवं खलु पापहं व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय स भवेद्वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णुसायुज्यमाप्नुयात् चान्द्रायणसहस्राणि कन्यादानशतानि च गवां लक्षसहस्राणि मुक्तिभागी भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः परं परस्मात् प्रकृतेरनादिमेकं निविष्टं बहुधा गुहायां सर्वालयं सर्वचराचरस्थं नमामि विष्णुं जगदेकनाथम् ॐ विष्णुपञ्जरकं दिव्यं सर्वदुष्टनिवारणम् उग्रतेजो महावीर्यं सर्वशत्रुनिकृन्तनं त्रिपुरं दहमानस्य हरस्य ब्रह्मणो हितं तदहं सम्प्रवक्ष्यामि आत्मरक्षाकरं नृणां पादौ रक्षतु गोविन्दो जङ्घे चैव त्रिविक्रमः ऊरू मे केशवः पातु कटिं चैव जनार्दनः नाभिं चैवाच्युतः पातु गुह्यं चैव तु वामनः उदरं पद्मनाभश्च पृष्ठं चैव तु माधवः वामपार्श्वं तथा विष्णुर्दक्षिणं मधुसूदनः बाहू वै वासुदेवश्च हृदि दामोदरस्तथा कण्ठं रक्षतु वाराहः कृष्णश्च मुखमण्डलम् माधवः कर्णमूले तु ऋषिकेशश्च नासिके नेत्रे नारायणो रक्षे ललाटं गरुडध्वजः कपोलौ केशवो रक्षेत् द्वैकुण्ठः सर्वतो दिशम् श्रीवत्साङ्कश्च सर्वेषा मङ्गानां रक्षको भवेत् पूर्वस्यां पुण्डरीकाक्ष आग्नेयां श्रीधरस्तथा दक्षिणे नारसिंहश्च नैऋत्यां माधवोऽवतु पुरुषोत्तमो वारुण्यां वायव्यां च जनार्दनः गदाधरस्तु कौबेर्या मीशान्यां पातु केशवः आकाशे च गदा पातु पाताले च सुदर्शनं सन्नद्धः सर्वगात्रेषु प्रविष्टो विष्णुपञ्जरः विष्णुपञ्जरविष्टोऽहं विचरामि महीतले राजद्वारे पथे घोरे सङ्ग्रामे शत्रुसङ्कटे नदीषु चरणे चैव चोरव्याघ्रभयेषु च डाकिनीप्रेतभूतेषु भयं तस्य न जायते रक्ष रक्ष महादेव रक्ष रक्ष जनेश्वर
रक्षन्तु देवताः सर्वा ब्रह्म विष्णुमहेश्वराः। जले रक्षतु वाराहः स्थले रक्षतु वामनः अटव्यां नारसिंहश्च सर्वतः पातु केशवः। दिवा रक्षतु मां सूर्यो रात्रौ रक्षतु चन्द्रमाः। पन्थानं दुर्गमं रक्षेत् सर्वमेव जनार्दनः। रोगविघ्नहतश्चैव ब्रह्मः गुरुतल्पगः। स्त्रीहन्ता बालघाती च सुरापो वृषलीपतिः। मुच्यते सर्वपापेभ्यो यः पठेन्नात्र संशयः। अपुत्रो लभते पुत्रं धनार्थी लभते धनं। विद्यार्थी लभते विद्यां मोक्षार्थी लभते गतिम्। आपदो हरते नित्यं विष्णुस्तोत्रार्थसम्पदा। यस्त्विदं पठते स्तोत्रं विष्णुपञ्जरमुत्तमम्। मुच्यते सर्वपापेभ्यो विष्णुलोकं स गच्छति। गोसहस्रफलं तस्य वाजपेयशतस्य च अश्वमेधसहस्रस्य फलं प्राप्नोति मानवः। सर्वकामं लभेदस्य पठनान्नात्र संशयः। जले विष्णुः स्थले विष्णुर्विष्णुः पर्वतमस्तके। ज्वालामालाकुले विष्णुः सर्वं विष्णुमयं जगत्। नारायणाय नलिनायतलोचनाय नाथाय पत्ररथनायकवाहनाय नालीकसद्मरमणीयभुजान्तराय नव्याम्बुदाभरुचिराय नमः परस्मै। ॐ नमो वासुदेवाय लोकानुग्रहकारिणे धर्मस्य स्थापनार्थाय यथेच्छवपुषे नमः। सृष्टिस्थित्यनुसंहारान् मनसा कुर्वते नमः। संहृत्य सकलान् लोकान् शायिने वटपल्लवे। सदानन्दाय शान्ताय चित्स्वरूपाय विष्णवे। स्वेच्छाधीनचरित्राय निरीशायेश्वराय च मुक्तिप्रदायिने सद्यो मुमुक्षूणां महात्मनां। वसते भक्तचित्तेषु हृदये योगिनामपि। चराचरमिदं कृत्स्नं तेजसा व्याप्य तिष्ठते। विश्वाधिकाय महतो महतेडोरडीयसे। तूयमानाय दान्ताय वाक्यैरुपनिषद्भवैः। अपारघोरसंसार सागरोत्तारहेतवे। नमस्ते लोकनाथाय लोकातीताय ते नमः। नमः परमकल्याण निधये परमात्मने। अच्युताय प्रमेयाय निर्गुणाय नमो नमः। नमः सहस्रशिरसे नमः सततभास्वते। नमः कमलनेत्राय नमोऽनन्ताय विष्णवे। नमस्त्रिमूर्तये धात्रे नमस्त्रियुगशक्तये। नमः समस्तसुहृदे नमः सततजिष्णवे। शङ्खचक्रगदापद्म धारिणे लोकधारिणे। स्फुरत्किरीटकेयूर मुकुटाङ्गदधारिणे। निर्द्वन्द्वाय निरीहाय निर्विकाराय वै नमः। पाहि मां पुण्डरीकाक्ष शरण्यशरणागतं। त्वमेव सर्वभूतानामाश्रयः परमागतिः। त्वयि स्थितं यथा चित्तं
न मे चञ्चलतां व्रजेत्। तथा प्रसीद देवेश शरण्यं त्वागतोऽस्म्यहम्। नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमो नमः। वासुदेवं हृषीकेशं वामनं जलशायिनं जनार्दनं हरिं कृष्णं श्रीवक्षं गरुडध्वजं वाराहं पुण्डरीकाक्षं नृसिंहं नरकान्तकम् अव्यक्तं शाश्वतं विष्णु मनन्तमजमव्ययम् नारायणं गदाध्यक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोद्धरं देवं भूधरं भुवनेश्वरं वेत्तारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमम् वैकुण्ठं दुष्टदमनं भूगर्भं पीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दिकेश्वरं रामं रामं हयग्रीवं भीमं रौद्रं भवोद्भवं श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधम् दामोदरं दयोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णु मानन्दं वसुदेवजं हिरण्यरेतसं दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्यायुतसमप्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं ज्योतिरूपमरूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेशं सर्वतोमुखं ज्ञानं कूटस्थमचलं ज्ञानदं परमं प्रभुं योगीशं योगनिष्णान्तं योगिनं योगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नाम शतं दिव्यं वैष्णवं खलु पापहम् व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय स भवेद्वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णुसायुज्यमाप्नुयात् चान्द्रायणसहस्राणि कन्यादानशतानि च गवां लक्षसहस्राणि मुक्तिभागी भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः परं परस्मात् प्रकृतेरनादिमेकं निविष्टं बहुधा गुहायां सर्वालयं सर्वचराचरस्थं नमामि विष्णुं जगदेकनाथम् ॐ विष्णुपञ्जरकं दिव्यं सर्वदुष्टनिवारणम् उग्रतेजो महावीर्यं सर्वशत्रुनिकृन्तनं त्रिपुरं दहमानस्य हरस्य ब्रह्मणो हितं तदहं सम्प्रवक्ष्यामि आत्मरक्षाकरं नृणाम् पादौ रक्षतु गोविन्दो जङ्घे चैव त्रिविक्रमः ऊरू मे केशवः पातु कटिं चैव जनार्दनः नाभिं चैवाच्युतः पातु गुह्यं चैव तु वामनः उदरं पद्मनाभश्च
पृष्ठं चैव तु माधवः वामपार्श्वं तथा विष्णुर्दक्षिणं मधुसूदनः बाहू वै वासुदेवश्च हृदि दामोदरस्तथा कण्ठं रक्षतु वाराहः कृष्णश्च मुखमण्डलम् माधवः कर्णमूले तु ऋषिकेशश्च नासिके नेत्रे नारायणो रक्षे ललाटं गरुडध्वजः कपोलौ केशवो रक्षेत् द्वैकुण्ठः सर्वतो दिशम् श्रीवत्साङ्कश्च सर्वेषा मङ्गानां रक्षको भवेत् पूर्वस्यां पुण्डरीकाक्ष आग्नेयां श्रीधरस्तथा दक्षिणे नारसिंहश्च नैऋत्यां माधवोऽवतु पुरुषोत्तमो वारुण्यां वायव्यां च जनार्दनः गदाधरस्तु कौबेर्या मीशान्यां पातु केशवः आकाशे च गदा पातु पाताले च सुदर्शनम् सन्नद्धः सर्वगात्रेषु प्रविष्टो विष्णुपञ्जरः विष्णुपञ्जरविष्टोऽहं विचरामि महीतले राजद्वारे पथे घोरे सङ्ग्रामे शत्रुसङ्कटे नदीषु चरणे चैव चोरव्याघ्रभयेषु च डाकिनी प्रेतभूतेषु भयं तस्य न जायते रक्ष रक्ष महादेव रक्ष रक्ष जनेश्वर रक्षन्तु देवताः सर्वा ब्रह्म विष्णु महेश्वराः जले रक्षतु वाराहः स्थले रक्षतु वामनः अटव्यां नारसिंहश्च सर्वतः पातु केशवः दिवा रक्षतु मां सूर्यो रात्रौ रक्षतु चन्द्रमाः पन्थानं दुर्गमं रक्षेत् सर्वमेव जनार्दनः रोगविघ्नहतश्चैव ब्रह्मः गुरुतल्पगः स्त्रीहन्ता बालघाती च सुरापो वृषलीपतिः मुच्यते सर्वपापेभ्यो यः पठेन्नात्र संशयः अपुत्रो लभते पुत्रं धनार्थी लभते धनं विद्यार्थी लभते विद्यां मोक्षार्थी लभते गतिम् आपदो हरते नित्यं विष्णुस्तोत्रार्थसम्पदा यस्त्विदं पठते स्तोत्रं विष्णुपञ्जरमुत्तमम् मुच्यते सर्वपापेभ्यो विष्णुलोकं स गच्छति गोसहस्रफलं तस्य वाजपेयशतस्य च अश्वमेधसहस्रस्य फलं प्राप्नोति मानवः सर्वकामं लभेदस्य पठनान्नात्र संशयः जले विष्णुः स्थले विष्णुर्विष्णुः पर्वतमस्तके ज्वालामालाकुले विष्णुः सर्वं विष्णुमयं जगत् नारायणाय नलिनायतलोचनाय नाथाय पत्ररथनायकवाहनाय नालीकसद्मरमणीयभुजान्तराय नव्याम्बुदाभरुचिराय नमः परस्मै ॐ नमो वासुदेवाय लोकानुग्रहकारिणे धर्मस्य स्थापनार्थाय यथेच्छवपुषे नमः
सृष्टिस्थित्यनुसंहारान् मनसा कुर्वते नमः। संहृत्य सकलान् लोकान् शायिने वटपल्लवे, सदानन्दाय शान्ताय चित्स्वरूपाय विष्णवे, स्वेच्छाधीनचरित्राय निरीशायेश्वराय च, मुक्तिप्रदायिने सद्यो मुमुक्षूणां महात्मनां, वसते भक्तचित्तेषु हृदये योगिनामपि। चराचरमिदं कृत्स्नं तेजसा व्याप्य तिष्ठते, विश्वाधिकाय महतो महतेडोरडीयसे, तूयमानाय दान्ताय वाक्यैरुपनिषद्भवैः, अपारघोरसंसार सागरोत्तारहेतवे, नमस्ते लोकनाथाय लोकातीताय ते नमः। नमः परमकल्याण निधये परमात्मने, अच्युताय प्रमेयाय निर्गुणाय नमो नमः। नमः सहस्रशिरसे नमः सततभास्वते, नमः कमलनेत्राय नमोऽनन्ताय विष्णवे, नमस्त्रिमूर्तये धात्रे नमस्त्रियुगशक्तये, नमः समस्तसुहृदे नमः सततजिष्णवे, शङ्खचक्रगदापद्म धारिणे लोकधारिणे, स्फुरत्किरीटकेयूर मुकुटाङ्गदधारिणे, निर्द्वन्द्वाय निरीहाय निर्विकाराय वै नमः। पाहि मां पुण्डरीकाक्ष शरण्यशरणागतं, त्वमेव सर्वभूतानामाश्रयः परमागतिः। त्वयि स्थितं यथा चित्तं न मे चञ्चलतां व्रजेत्, तथा प्रसीद देवेश शरण्यं त्वागतोऽस्म्यहम्। नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमो नमः। वासुदेवं हृषीकेशं वामनं जलशायिनं, जनार्दनं हरिं कृष्णं श्रीवक्षं गरुडध्वजं, वाराहं पुण्डरीकाक्षं नृसिंहं नरकान्तकम्, अव्यक्तं शाश्वतं विष्णुमनन्तमजमव्ययम्, नारायणं गदाध्यक्षं गोविन्दं कीर्तिभाजनं, गोवर्धनोद्धरं देवं भूधरं भुवनेश्वरं, वेत्तारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं, चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं, वैकुण्ठं दुष्टदमनं भूगर्भं पीतवाससं, त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दिकेश्वरं, रामं रामं हयग्रीवं भीमं रौद्रं भवोद्भवं, श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधं, दामोदरं दयोपेतं केशवं केशिसूदनं, वरेण्यं वरदं विष्णुमानन्दं वसुदेवजं, हिरण्यरेतसं दीप्तं पुराणं पुरुषोत्तमं, सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं, हिरण्यतनुसङ्काशं सूर्यायुतसमप्रभं, मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं, ज्योतिरूपमरूपं च स्वरूपं रूपसंस्थितं, सर्वज्ञं सर्वरूपस्थं सर्वेशं सर्वतोमुखं, ज्ञानं कूटस्थमचलं
ज्ञानदं परमं प्रभुं योगीशं योगनिष्णान्तं योगिनं योगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नाम शतं दिव्यं वैष्णवं खलु पापहं व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय स भवेद्वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णुसायुज्यमाप्नुयात् चान्द्रायणसहस्राणि कन्यादानशतानि च गवां लक्षसहस्राणि मुक्तिभागी भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः परं परस्मात् प्रकृतेरनादिमेकं निविष्टं बहुधा गुहायां सर्वालयं सर्वचराचरस्थं नमामि विष्णुं जगदेकनाथम् ॐ विष्णुपञ्जरकं दिव्यं सर्वदुष्टनिवारणम् उग्रतेजो महावीर्यं सर्वशत्रुनिकृन्तनं त्रिपुरं दहमानस्य हरस्य ब्रह्मणो हितं तदहं सम्प्रवक्ष्यामि आत्मरक्षाकरं नृणाम् पादौ रक्षतु गोविन्दो जङ्घे चैव त्रिविक्रमः ऊरू मे केशवः पातु कटिं चैव जनार्दनः नाभिं चैवाच्युतः पातु गुह्यं चैव तु वामनः उदरं पद्मनाभश्च पृष्ठं चैव तु माधवः वामपार्श्वं तथा विष्णुर्दक्षिणं मधुसूदनः बाहू वै वासुदेवश्च हृदि दामोदरस्तथा कण्ठं रक्षतु वाराहः कृष्णश्च मुखमण्डलं माधवः कर्णमूले तु ऋषिकेशश्च नासिके नेत्रे नारायणो रक्षे ललाटं गरुडध्वजः कपोलौ केशवो रक्षेत् द्वैकुण्ठः सर्वतो दिशं श्रीवत्साङ्कश्च सर्वेषा मङ्गानां रक्षको भवेत् पूर्वस्यां पुण्डरीकाक्ष आग्नेयां श्रीधरस्तथा दक्षिणे नारसिंहश्च नैऋत्यां माधवोऽवतु पुरुषोत्तमो वारुण्यां वायव्यां च जनार्दनः गदाधरस्तु कौबेर्या मीशान्यां पातु केशवः आकाशे च गदा पातु पाताले च सुदर्शनं सन्नद्धः सर्वगात्रेषु प्रविष्टो विष्णुपञ्जरः विष्णुपञ्जरविष्टोऽहं विचरामि महीतले राजद्वारे पथे घोरे सङ्ग्रामे शत्रुसङ्कटे नदीषु चरणे चैव चोरव्याघ्रभयेषु च डाकिनीप्रेतभूतेषु भयं तस्य न जायते रक्ष रक्ष महादेव रक्ष रक्ष जनेश्वर रक्षन्तु देवताः सर्वा ब्रह्म विष्णुमहेश्वराः जले रक्षतु वाराहः स्थले रक्षतु वामनः अटव्यां नारसिंहश्च सर्वतः पातु केशवः दिवा रक्षतु मां सूर्यो
रात्रौ रक्षतु चन्द्रमाः पन्थानं दुर्गमं रक्षेत् सर्वमेव जनार्दनः रोगविघ्नहतश्चैव ब्रह्मः गुरुतल्पगः स्त्रीहन्ता बालघाती च सुरापो वृषलीपतिः मुच्यते सर्वपापेभ्यो यः पठेन्नात्र संशयः अपुत्रो लभते पुत्रं धनार्थी लभते धनं विद्यार्थी लभते विद्यां मोक्षार्थी लभते गतिम् आपदो हरते नित्यं विष्णुस्तोत्रार्थसम्पदा यस्त्विदं पठते स्तोत्रं विष्णुपञ्जरमुत्तमम् मुच्यते सर्वपापेभ्यो विष्णुलोकं स गच्छति गोसहस्रफलं तस्य वाजपेयशतस्य च अश्वमेधसहस्रस्य फलं प्राप्नोति मानवः सर्वकामं लभेदस्य पठनान्नात्र संशयः जले विष्णुः स्थले विष्णुर्विष्णुः पर्वतमस्तके ज्वालामालाकुले विष्णुः सर्वं विष्णुमयं जगत् इति श्रीब्रह्माण्डपुराणे इन्द्रनारदसंवादे श्रीविष्णुपञ्जरस्तोत्रं सम्पूर्णम्।